ॐ श्री गणेशाय नमः। अथ श्री चन्द्रस्तोत्र। श्वेताम्बरः श्वेतवपुः किरीटी, श्वेतद्युतिर्दण्डधरो द्विबाहुः, चन्द्रोऽमृतात्मा वरदः शशाङ्कः, श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं, नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः, हरस्य मुकुटावासः भालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं, सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं, ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ कवचम्। अस्य श्री चन्द्रकवच स्तोत्रमन्त्रस्य गौतम ऋषिः अनुष्टुप् छन्दः। श्रीचन्द्रो देवता, चन्द्रप्रीत्यर्थं जपे पाठे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं, वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। शशि पातु शिरोदेशं, भालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु, श्रुति पातु निशापतिः। प्राणं क्षपाकरः पातु, मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः, स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु, वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो, नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः, कटिं पातु सुधाकरः। ऊरू तारापतिः पातु, मृगाङ्को जानुनी सदा। अब्धिजः पातु मे जङ्घे, पातु पादौ विधुः सदा। सर्वाणि अन्यानि चाङ्गानि, पातु चन्दूखिलं वपुः। एतद्धि कवचं दिव्यं, भुक्तिमुक्तिप्रदायकं। यः पठेत् शृणुयाद्वापि, सर्वत्र विजयी भवेत्। योऽसौ वज्रधरो देव, आदित्यानां प्रभुर्मतः। सहस्रनयनश्चन्द्र, ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां, सप्तार्चिरमितद्युतिः। चन्द्रोपरागसम्भूताम्, अग्निः पीडां व्यपोहतु। यः कर्मसाक्षी लोकानां, यमो महिषवाहनः। चन्द्रोपरागसम्भूतां, ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात्, प्रलयानिलसन्निभः। करालो निरतिश्चन्द्र, ग्रहपीडां व्यपोहतु। नागपाशधरो देवो, नित्यं मकरवाहनः। सलिलाधिपतिश्चन्द्र, ग्रहपीडां व्यपोहतु। प्राणरूपो हि लोकानां, वायुः कृष्णमृगप्रियः।
चन्द्रोपरागसम्भूताम् ग्रहपीडाम् व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतम् कलुषम् मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजम् दोषम् विनाशयतु सर्वदा श्रीचन्द्रदेवार्पणमस्तु। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यम् प्रददातु देवः दधिशङ्खतुषाराभम् क्षीरोदार्णवसम्भवम् नमामि शशिनम् सोमम् शम्भोर्मुकुटभूषणम् क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः भालचन्द्र नमोऽस्तु ते सुधायया यत्किरणाः पोषयन्त्योषधीवनाम् सर्वान्नरसहेतुं तम् नमामि सिन्धुनन्दनाम् राकेशं तारकेशं च रोहिणीप्रियसुन्दरम् ध्यायतां सर्वदोषघ्नम् नमामिन्दुं मुहुर्मुहुः अथ कवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थम् जपे पाठे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलम् वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यम् शशिनः कवचं शुभम् शशि पातु शिरोदेशम् भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाणि अन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूताम् अग्निः पीडां व्यपोहतु यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूताम् ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः
करालो निरतिश्चन्द्र ग्रहपीडां व्यपोहतु नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतु प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा श्रीचन्द्रदेवार्पणमस्तु। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः भालचन्द्र नमोऽस्तु ते सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः अथ कवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे पाठे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाणि अन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः
चन्द्रोपरागसम्भूताम् अग्निः पीडां व्यपोहतु यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निरतिश्चन्द्र ग्रहपीडां व्यपोहतु नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतु प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा श्रीचन्द्रदेवार्पणमस्तु। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः भालचन्द्र नमोऽस्तु ते सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः अथ कवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे पाठे विनियोगः समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभं शशि पातु शिरोदेशं भालं पातु कलानिधिः चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा करौ सुधाकरः पातु वक्षः पातु निशाकरः हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः ऊरू तारापतिः पातु मृगाङ्को जानुनी सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाणि अन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकं
यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतु। मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूताम् अग्निः पीडां व्यपोहतु। यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु। रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निरतिश्चन्द्र ग्रहपीडां व्यपोहतु। नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतु। प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु। योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतु। योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा। श्रीचन्द्रदेवार्पणमस्तु। श्वेताम्बरः श्वेतवपुः किरीटी श्वेतद्युतिर्दण्डधरो द्विबाहुः चन्द्रोऽमृतात्मा वरदः शशाङ्कः श्रेयांसि मह्यं प्रददातु देवः। दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावासः भालचन्द्र नमोऽस्तु ते। सुधायया यत्किरणाः पोषयन्त्योषधीवनं सर्वान्नरसहेतुं तं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायतां सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ कवचम् अस्य श्रीचन्द्रकवच स्तोत्रमन्त्रस्य गौतमऋषिः अनुष्टुप् श्रीचन्द्रो देवता चन्द्रप्रीत्यर्थं जपे पाठे विनियोगः। समं चतुर्भुजं वन्दे केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपे नित्यं शशिनः कवचं शुभम्। शशि पातु शिरोदेशं भालं पातु कलानिधिः। चक्षुषी चन्द्रमः पातु श्रुति पातु निशापतिः। प्राणं क्षपाकरः पातु मुखं कुमुदबान्धवः। पातु कण्ठं च मे सोमः स्कन्धे जैवात्रिकस्तथा। करौ सुधाकरः पातु वक्षः पातु निशाकरः। हृदयं पातु मे चन्द्रो नाभिं शङ्करभूषणः। मध्यं पातु सुरश्रेष्ठः कटिं पातु सुधाकरः।
ऊरुतारापतिः पातु मृगाङ्को जानुनि सदा अब्धिजः पातु मे जङ्घे पातु पादौ विधुः सदा सर्वाणि अन्यानि चाङ्गानि पातु चन्दूखिलं वपुः एतद्धि कवचं दिव्यं भुक्तिमुक्तिप्रदायकम् यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतु मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूताम् अग्निः पीडां व्यपोहतु यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निरतिश्चन्द्र ग्रहपीडां व्यपोहतु नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतु प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतु योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतु योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा श्रीचन्द्रदेवार्पणमस्तु।